प्राणः प्राणस्तेयो यस्ते प्राणः ते प्राणः प्राणस्ते ते प्राणः पशुषु पशुषु प्राणस्ते ते प्राणः पशुषु प्राणः पशुषु पशुषु प्राणः प्राणः पशुषु प्रविष्टः प्रविष्टः पशुषु प्राणः प्राणः पशुषु प्रविष्टः पशुषु प्रविष्टः प्रविष्टः पशुषु पशुषु प्रविष्टो देवानां देवानां प्रविष्टः पशुषु पशुषु प्रविष्टो देवानां प्रविष्टो देवानां देवानां प्रविष्टः प्रविष्टो देवानां विष्ठां विष्ठां देवानां प्रविष्टः प्रविष्टो देवानां विष्ठां प्रविष्ट इति प्रविष्टः देवानां विष्ठां विष्ठां देवानां देवानां विष्ठामन्वनु विष्ठां देवानां देवानां विष्ठामनु विष्ठामन्वनु विष्ठां विष्ठामनुयो योनु विष्ठां विष्ठामनुयः विष्ठामिति विष्ठाम् अनुयो योन्वनुयो वितस्ते वितस्ते योन्वनुयो वितस्ते यो वितस्ते वितस्ते यो यो वितस्थात्मन्वानात्मन्वान् वितस्ते यो यो वितस्थात्मन्वान् वितस्थात्मन्वानात्मन्वान् वितस्थे वितस्थात्मन्वान् सोम सोमात्मन्वान् वितस्थे वितस्थात्मन्वान् सोम वितस्थ इति वितस्थे आत्मन्वान् सोम सोमात्मन्वानात्मन्वान् सोम घृतवान् घृतवान् सोमात्मन्वानात्मन्वान् सोम घृतवान् आत्मन्वानित्यात्मन्वान् सोम घृतवान् घृतवान् सोम सोम घृतवान् हि घृतवान् सोम सोम घृतवान् हि घृतवान् हि घृतवान् घृतवान् हि भूत्वा भूत्वा हि घृतवान् घृतवान् हि भूत्वा घृतवान् इति घृतवान् हि भूत्वा भूत्वा हि भूत्वाग्निमग्निं भूत्वा हि भूत्वाग्निं भूत्वाग्निमग्निं भूत्वा भूत्वाग्निं गच्छ गच्छाग्निं भूत्वा भूत्वाग्निं गच्छ अग्निं गच्छ गच्छाग्निमग्निं गच्छ स्वर्गच्छाग्निमग्निं गच्छ स्वः गच्छ स्वर्गच्छ गच्छ स्वर्यजमानाय यजमानाय स्वर्गच्छ गच्छ स्वर्यजमानाय स्वर्यजमानाय यजमानाय स्वस्वर्यजमानाय विन्द विन्द यजमानाय स्वस्वर्यजमानाय विन्द यजमानाय विन्द विन्द यजमानाय यजमानाय विन्द विन्दे विन्द